यदिन्द्राहं यथा त्वमीशीयवस्व एक इत् स्तोता मे गोषखा स्यात्। शिक्षेयमस्मै दित्सेयं सचीपते मनीषिणे यदहं गोपतिः स्याम्। धेनुष्ट इन्द्र सूनृता यजमानाय सुन्वते गामस्वं विद्युषी दुहे। न ते वर्ता स्थिराधस इन्द्र देवो न मर्त्याः यद्दित्ससि स्तुतो मघम्। यज्ञ इन्द्रमवर्धयद्यद्भूमिं व्यवर्धयत् चक्राणवोपशं दिवि वावृधानस्य ते स्वाधनानि जिज्ञुषाः। भूतिन्दरिक्षपतिरन्मते सोमस्य रोचना इन्द्रो यदभिनद्बलम्। उद्गाजदङ्गीरोभ्याविष्कृण्वन् गुहासतीः अर्वाञ्चं ननुते बलम्। इन्द्रेण रोचना दिवो दृढानि दृंहितानि च स्थिराणि न परानुदे। अपामोर्निर्मदन्निवस्तोम इन्द्रादिराजते विधे मदाः अराजिषुः। त्वं विस्तोमवर्धन इन्द्रास्युक्थवर्धनः स्तोतॄणामुतभद्रकृत्। इन्द्रमित्येषिनाहरी सोमपेयाय वक्षतः उपयज्ञं सुराधसम्। अपां फेनेन नमुचे शिर इन्द्रोदवर्ध्वजः विश्वायदजयस्पृधाः। मायाभिरुत्सृत्सर इन्द्रद्यामारुरुक्षतः अवदस्योऽमृदोमुखाः। असुन्वामिन्द्रसंसदं विषूचीं जनासजः सोमपावुत्तरो भवन्। तम् अभिप्रकायतपुरुहूतं पुरुष्टुतम् इन्द्रं गीर्भिस्तविषमाविवासत। यस्य द्विवर्गसो बृहत्सहो दाधाररोदसी। गिरीङ्ग्रज्राम् अपस्वरवृषत्वना सराजसि पुरुष्टुताम् एको वृत्राणि जिघ्नसे। इन्द्रजैत्राश्रवस्याः जयन्तवे तं ते पदं गृणीमसि वृषणं वृत्सुसा सहिम्। लोककृत्नुमद्रिवो हरिश्रियम् येन ज्योतिं शायवे मनवे च विवेदिथ। मन्दानो अस्य बर्हिषो विराजसि तदद्या चित्तबुद्धिनोऽनुष्टुवन्ति पूर्वथा। वृषपत्नीरपोजया दिवे दिवे तवत्यजिन्द्रियं बृहत्तव सुष्णमुदक्रतुम्। वज्रं दिशादिधिषणावरेण्यम् तव द्यौरिन्द्रपौंस्यं पृथिवी वर्धति श्रवाः। त्वामापः पर्वतासश्च हिन्विरे त्वां विष्णुर्बृहन् क्षयो मित्रो गृह्णाति वरुणः। त्वां श्रद्धो मदत्यनुमारुतम् त्वं वृषादनानां मङ्गिष्ठ इन्द्रजिज्ञिषे। तत्रा विश्वास्वपत्यानि दधिषे तत्रा त्वं पुरुष्टुताम् एको वृत्राणि तोषसे। नान्य इन्द्रात्करणं भूय इन्द्रति यदिन्द्रमन्मसस्वानानाहमन्तभूतये। अस्माकेभिर्नृभिरस्तास्वर्जय परं क्षयाय नो महे विश्वारूपाण्याभिषम्। इन्द्रं जैत्राय हर्षया सचीपतिम् प्रसम्राजं चर्षणीनामिन्द्रं स्तोतानव्यं गीर्भिः। नरं वृषाहं मङ्गिष्ठम् यस्मिन्नुक्था निरण्यन्ति विश्वानि च स्रवस्याः। अपामपो न समुद्रे तं सुष्टुत्या विवासे ज्येष्ठराजं भरे कृत्रम् महोवाजिनं सनिभ्याः। यस्यानूनागभीरामदाहुरवस्तरुत्राः। हर्षवन्तः शूरसातौ। तमिद्धनेषु हितेष्वधिवाकाय हवन्ते। येषामिन्द्रस्ते जयन्ति। तमिच्छौत्नैरार्यम् कृतेभिश्चर्षणयाः। एष इन्द्रो वरिवस्कृत्। इन्द्रो ब्रह्मेन्द्र ऋषिरिन्द्रः पुरो पुरुहूतः। महान्महीभिः सजीभिः। तस्त्वां सहव्यः सत्यः सत्त्वादुविकूर्मिः। एकश्चित्सन्नभिभूतिः। तमर्केभिस्तम् सामभिस्तम् गायत्रैश्चर्षणयाः। इन्द्रम् वर्धन्ति क्षितयाः। प्रणेतारम् वस्यो अच्छाकर्तारम् ज्योतिः समत्सु। सासह्वांसम् युधामित्रान्। स नः पप्रिः पारयाति स्वस्ति नावा पुरुहूतः। इन्द्रो विश्वादिद्विषाः। तत्त्वन्न इन्द्रवाजेभिर्दशस्या च गातुया च। अच्छाचनः सुम्नम् नेषि। आयाहि सुषुमाहित इन्द्र सोमम् पिबा इमम्। एदम् बर्हिः सदो मम। आत्वा ब्रह्मयुजा हरी वहतामिन्द्रकेशिना। उपब्रह्माणि न शृणु। ब्रह्माणस्त्वा वयम् युजासो मपामिन्द्रसोमिनाः। सुतावन्तो हवामहे। आनो याहि सुतावतोऽस्माकम् सुष्टुतिरुप। विभासुषि पृन्नन्धसः। आते सिञ्चाभिकुक्षोरगात्राभिधावतु। गृभाय जिह्वजा मधु। स्वादुष्टे अस्तु संसुते मधुमान् तन्वे। एतव सोमः समस्तु ते हृदे। अयमुत्वा विचर्षणे जनीरिवाभिसंवृतः। प्रसोम इन्द्रसर्पतु। विग्रीवो वपोदरः सुबाहुरन्ध सोमदे। इन्द्रो वृत्राणि जिघ्नते। पुरस्त्वम् विश्वस्येषा नवोजसा। वृत्राणि वृत्रहञ्जहि। दीर्घस्ते अस्त्वम् कुशो येनावसु प्रयच्छसि। यजमानाय सुन्वते। अयन्त इन्द्रसोमो निपूतो अधिबर्हिषि। ये हीमस्य द्रवा पिब। साजीगो साजीपूजनायम् रणायते सुतः। आखण्डलप्रभूयसे। यस्ते शृङ्गवृषो न पात्प्रणपात्कुण्डपाय्याः। यस्मिन् वास्तोष्पदे ध्रुवास्थूनाम् सत्रम् सोम्यानाम्। रत्सो भेत्ता पुराम् शश्वतीनामिन्द्रो मुनीनाम् सखा। रागुदानर्यजतो गवेषणयेकः सन्नभिभूयसः। भूर्निमस्वम् नयत्तुजा पुरो गृभेन्द्रम् सोमस्य पीतये। इदम् नूनमेषाम् सुम्नम् भिक्षेतमर्त्याः। आदित्यानामपूर्व्यम् सवीमणि। अनर्वाणो ह्येषाम् पन्था आदित्यानाम्। अलब्धाः सन्ति पाजवस्तुके वृथाः। तत्सुरः सविता भगो वरुणो मित्रो अर्जमा। शर्म यच्छन्तु सप्रथो यजीमहे। देवेभिर्देव्यधितेरिष्टभर्मन्नागहि। स्मत्सूरिभिः पुरप्रियेषु शर्मभिः। ये हि पुत्रासो अदितेर्विदर्द्वेषाम् सियोतवे। अम्भोश्चेदुरुचक्रयो नेहसाः। अदितिर्नो दिवा पशुमदितिर्नक्तमध्वजाः। अदितिः पात्वम् हसः सदा वृथा। उदस्यानो दिवा मतिरदितिरुत्यागमत्। सा सन्तादिमयस्करदवसृधाः। उदत्या दैव्याभिषजा नः करतो अश्विना। युजाताभितो रथो अपसृधाः समग्निरग्निभिः करच्छन्नस्तपतु सूर्याः। संवातो वात्मरपा अपसृधाः अपामी वामपसृधमपसेधत दुर्मतिम्। आदित्यासो युयोतनानो अंहसः युयोतासरुमस्मदा आदित्यास उतामतिम्। ऋषग्वेषः कृणुत विश्ववेदसः तत्सुनः शर्म यच्छादित्यायन्मुमोचति। येन त्वन्दं शिलेन सत्सुदानवः यो नः कश्चिद्रिरक्षति रक्षस्वेन मर्त्याः। स्वैषदेवैरिषेष्टयुर्जनाः समित्तमघमस्मवद्दुःस्वं सम्मत्यं रिपुम्। यो अस्मत्रा दुर्घणावामुपद्वयोः पाकत्रास्थन देवा हृत्सुजानीतमर्त्यम्। उपद्वयं चाद्वयं च वसवः आशर्म पर्वतानामोतापां ऋणीमहे। यावाक्षामारे अस्मद्रपस्कृतम् येनो भद्रेण शर्मणा युष्माकं नावावसवः। अधिविश्वानि दुरितापि वर्तन सुचेतनाय तत्सु नो द्राघीयायुर्जीवसेः। आदित्यासः सुमहसः कृणोतन यज्ञो हीलो भो अन्तर आदित्या अस्ति मृणत। युष्मे यद्वो अपिश्वसि स जाते बृहद्वरूथं मरुतां देवं त्रातारमश्विना। मित्रमीमहे वरुणं स्वस्तये अनेहो मित्रार्यमन्त्रवद्वरुणसंस्यम्। निवरोधं मरुतो यन्तनच्छर्दिः ये सिद्धिमृत्युबन्धव आदित्यामनभस्मसि। रसोनायुर्जीवसे तिरेतन रङ्गोर्धया स्वर्णं देवासो देवमरतिं दधन्विरे। देवत्राहर्यमोहीरे विभूतराजिं विप्रतिप्रसोजिषमग्निमीरिष्मयन्तुरम्। अस्य मेधस्य सोम्यस्य शोभरे प्रेमध्वराय पूर्व्यम्। यजिष्ठं तावमहे देवं देवत्राहोतारममर्त्यम्। अस्य यज्ञस्य सुक्रतुम् ऊर्जो नपातं सुभगं सुदीदिमग्निं श्रेष्ठशोचिषम्। सना मित्रस्य वरुणस्य सो अपामासुम्नं यक्षते दिवि। यः समिधाय आहूति यो वेदेन ददा समर्तो अग्नये। यो नमसा स्वध्वरः तस्येदर्वं तोरं हयन्त आशवस्तस्य द्युम्नितमञ्जसाः। न तमं हो देवकृतं कुतश्चन नमत्यकृतं न सत्। स्वप्नयो वो अग्निभिः श्यामसूनो सहसऊर्जाम्बते। सुवीरस्त्वमस्मयोः प्रशंसमानो अतिथिर्न मित्रियोऽग्निरथो न वेद्याः। द्वे क्षेमासो अपि सन्ति साधवस्त्वं राजा रयीणाम्। सो अद्धाधा स्वध्वरोऽग्नेमर्तः सुभगसः प्रशंस्याः। सधीभिरस्तु सनीता यस्य त्वमूर्ध्वो अध्वराय तिष्ठसि क्षयद्वीरः साधते। सो अर्वद्भिः सनीता सवीपन्युभिः सशूरैः सनीता कृतम्। तस्याग्निर्वपुर्गृहे स्तोमं च नो दधीत विश्ववार्यः। हव्या वावे विषद्विषाः विप्रस्य वास्तु गतः सहसो यहो भक्षूतमस्य राजिषु। अमोदेवमुपरिमर्त्यं कृधिवसो विविदुषो वचाः। यो अग्निं हव्यदातिभिर्नमोभिर्वा सुदक्षमा विवासति। गिरा वा गिरशोचिषम् समिधायो निशीतीता सददितिं धामभिरस्य मर्त्याः। विश्वेत्सधीभिः सुभगो जनाँ अधिद्युम्नैरुद्नजीवतारिषत्। तदग्ने द्युम्नमाभर यत्सासहत्सदने कञ्चिदत्रिणम् मन्यं जनस्य दूढ्याः। येन चष्टे वरुणो मित्रो अर्यमा येन नासत्या भगाः। अयं तत्ते शवसा गातुमित्तमा इन्द्रत्वोता विधेमहि। एधेदग्ने स्वाध्यो ये त्वा विप्रणिदधिरे चक्षसं विप्रासो देव सुक्रतुम्। तयिद्वेदिं सुभगदाहुतिं ते सोतुं चक्रिरे दिवि। तयिद्वाजेभिर्जज्ञुर्महद्धनं ये त्वे कामं येरिरे। भद्रो नो अग्निराहूतो भद्रा रातिः सुभगभद्रो अध्वरः। भद्रा उत प्रशस्तयः। भद्रं मनः कृणुष्व वृत्रतूर्ये येना समत्सु सासहाः। अवस्थिरातनुहि भूरि सर्धतां वनेमा ते अभिष्टिभिः। ईळे गिरामनुर्हितं यं देवा दूतमरतिन्येधिरे। यजिष्ठं हव्यवाहनम् दिग्मजं भायतरुणाय राजते प्रयोगाय स्रग्नये। यः पिंसते सूनृताभिः सुवीर्यमग्निर्घृतेभिराहूतः। यदी घृतेभिराहूतो वासीमग्निर्भरतमुच्चावच असूर इव निर्निजम्। यो हव्यान्यैरायतामनुर्हितो देव आसासु गन्धिना। इवास देवार्याणि स्वध्वरो होता देवो अमर्त्यः। जलग्ने मर्त्यस्त्वं स्यामहं मित्रमहो अमर्त्यः। सहसस्सूनबाहुत न त्वा रासीयाभिशस्तये वसोनपावत्वाय सन्त्य। न मे स्तोतामतीवानदुर्हितस्यादग्नेन पापया। विदुर्न पुत्रः सुभृतो दुरोण आदेवान्ये प्रणो हरिः। तवाहमग्नभूतिभिर्नेदिष्टाभिः सचे यजोषमावसो। सदा देवस्य मर्त्याः। तव क्रत्वासनेजं तव रातिभिरग्ने तव प्रशस्तिभिः। त्वामिराहुः प्रमादिं वसो ममाग्ने हर्षस्वदातवे। रसो अग्ने तवोतिभिः सुवीराभिस्तिरते वाजधर्मभिः। यस्य त्वं सख्यमावराः। तव द्रप्सो नीलवान् वासरित्रियन्धानस्य स्तमाददे। त्वं महीनामुषसामसि प्रियः क्षपो वस्तुषु राजसि। तमागन्मसोभरयः सहस्रमुष्कान् स्वभिष्टिमवसे। सम्राजं दासदस्यवम्। यस्य ते अग्ने अन्ये अग्नय उपक्षितो भजाजीव। विपो न द्युम्नानि युवेदनानां तव क्षत्राणि वर्धयन्। यमादित्यासो अद्रुहः पारं नयतमत्यम्। मघोनां विश्वेषां सुदानवः। यूयं राजानः कञ्चिच्चर्षणीसः क्षयन्तं मानुषा अनु। वयं ते वो वरुणमित्रार्यमन् स्यामे धृतस्य रथ्याः। अदान्मे पौरुगुत्स्यः पञ्चाशतं त्रसदस्युर्वधूनां। ब्रह्मिष्ठो अर्यः सत्त्वादिः। उत मे प्रययोर्वययोः सुवास्त्वा अधिरुग्वनि। तिसॄणाम् सप्ततीनाम् श्यावः प्रणेता भुवद्वसुर्धियानाम् पतिः। आगन्तामारीषण्यतः प्रस्थावानो मापस्थादासमन्यवः स्थिराजिन्नमयिष्णवः। वेणुपविभिर्मरुतर्भक्षण आरुद्रासः सुदीतिभिः। इषाणो अद्यागता पुरुस्पृहो यज्ञमासो भरीयवः। विद्माहि रुद्रियाणां शुष्ममुग्रं मरुतां शिमीवताम् विष्णोरेषस्य मीढुषाम्। विद्वीपानि पापदन्तिष्ठद्दुच्छुनोभे रोदसी। प्रधन्वान्यैरतशुभ्रखादयो यदेजधस्वभानवः। अच्युताचिद्वो अध्वन्नानानदति पर्वतासो वनस्पतिः। भूमिर्यामेषु वेदते। अमायवो मरुतो यातवेद्योर्जिहीतमुत्तरा बृहत्। यत्रानरोदेति सते तनूष्वात्वक्षांसि बाह्वोजसः। स्वधामनुश्रियं नरो महित्वेषा अमवन्तो वृषप्सवः। वहन्ते अह्रूतप्सवः। गोभिर्बाणो अद्यते सोभरीणां रथे कोशे हिरण्यये। गोबन्धवस्तु जाता स जिषे भुजे महान्तो न स्मरसेनु। प्रतीपो वृषदञ्जयो वृष्णे शब्दाय मारुताय भरध्वम्। हव्या वृषप्रयाव्ने वृषणस्वेन मरुतो वृषप्सुना रथेन वृषनाभिना। आश्येनासो न पक्षिणो वृथा नरो हव्यानो वीतये गत। समानमञ्जेषां विभ्राजन्ते रुक्मासो अधिबाहुषु। न विद्युतदृष्टजाः तमुग्रासो वृषणमुग्रबाहवो न किष्टनूषु जेतिरे। स्थिराधन्वान्यायूधारथेषु वोनीकेष्वधिस्त्रियाः। येषामन्नो न सप्रथो नामत्रेषं सस्वतामेकमिद्भुजे। मयो न पित्र्यं सह तान्वन्दस्व मरुतस्तामुपस्तु हितेषां हि धुनीनाम्। अराणां न च रमस्तदेषां दानामह्नातदेषाम्। सुभगस्य भूतिष्वासपूर्वासु मरुतोऽभ्युष्टिषु। यो वा नूनमुदासति यस्य वायूयं प्रति वाजिनो नर आहव्या वीतये गता। अभिरद्युम्नैरुतवाजसादिभिः सुम्नावो धूतयो नसत्। यथा रुद्रस्य सूनवो दिवो वसन्त्यसूरस्य वेधसाः। युवानस्तते सत्। ये चार्हन्ति मरुतः सुरानभस्मन्मेरुषस्तरन्ति ये। अतस्तिदानमुपमस्य सा हृदा युवानाववृध्वम्। यूनभूषुणविष्टया वृष्णः पावकान् अभिशोभरे गिरा। गायगायीव चर्कृषत्। साहाये सन्ति मुष्टिहे वहव्यो विश्वासु पृत्सुहोतृषु। कृष्णश्चन्द्रान्न सस्रवस्तमां गिरावन्दस्व मरुतो अह। गावश्चिद्घासमन्यवस्य जात्येन मरुतस्तबन्धवः। विहते ककुभो मिथः। मर्तश्चिद्वो नृतवो रुक्मवक्षस उपभ्रातृत्वमायति। अधीनो गातमरुतः सदा हिव आवित्वमस्ति निद्रुवि। मरुतो मारुतस्य न आभेषजस्य वहता सुदानवः। यूयं सखायः सप्तयः। याभिः सिन्धुमवधयाभिस्तूर्वधयाभिर्दशस्यथा कृमिम्। मयो नो भूतोतिभिर्मयो भुवः शिवाभिरसचद्विषः। यत्सिन्धौ यदसिक्न्यां यत्समुद्रेषु मरुतः सुबर्हिषः यत्पर्वतेषु भेषजम्। विश्वं पश्यन्तो बिभृता तनूष्वा तेना नो अधि वोचत। क्षमारपो मरुत आतुरस्य न इष्कर्ता विह्रुतं पुनः। भद्रं नो अपि वातय मनः। हरिः ॐ। वयमुत्त्वामूर्यस्तूरं न कश्चिद्भरन्तो वस्यवाः वाजे चित्रं हवामहे। उपत्वा कर्मन्नूतये स नो युवोऽग्रश्चक्रामयो धृषत्। त्वामिध्यवितारं ववृमहे सखाय इन्द्रसानसिम्। आयाहीम इन्दवोऽश्वपते गोपत उर्वरापते। सोमं सोमपते पिब। भयं हित्वा बन्धुमन्तमबन्धवो विप्रास इन्द्रये भीम। या ते धामानि वृषभतेभिरागहि विश्वेभिः सोमपीतये। सीदन्तस्ते वयो यथा गोश्रीते मधौ मधिरे विवक्षणे। अभित्वामिन्द्रनो नुमः। अच्छा तत्त्वैना नमसा वदामसि किं मुहुस्तिग्वदीदयः। सन्ति कामासो हरिवो दधिष्वां स्मो भयं सन्ति नो धियाः। नूत्नायदिन्द्रते भयमूति अभूमनहि नूते अद्रिवः। विद्वा पुरा परीणसः। विद्वा सखित्वमुतसूरभोज्या अमाते तावदृण्णीमहे। उतो समस्मिन्नाशीषीहिनो वसो वाजे सुषिप्रगोमति। यो न इदमीदं पुरा प्रवस्य आनिनायतमो वस्तुषे। सखाय इन्द्रमूतये। अर्यश्वं सत्त्वजिं चर्षणीसहं सहिष्मायो अमन्दत। आतुनः श्रवयसि गव्यमश्व्यं स्तोतृभ्यो मघवासनम्। प्रजाहस्तिविद्युजा वयं प्रतिश्वसन्तं वृषभब्रुवीमहि। संस्थे जनस्य गोमतः। येव कारे पुरुहूतकारिणोऽभितिष्ठेम धूर्ध्याः। नृभिर्वृत्रं हन्याम सूषयाम चावेरेन्द्रप्रणोधियाः। अभ्रातृव्यो अनात्मनाभिरिन्द्रजनुषा सनादसि। युधेधावित्वमिच्छसे। न गीरेवन्तं सख्याय विन्दसे पीयन्ति ते सुरास्वाः। यदा कृणोषीनरं समूहस्यादित्वितेव हूयसे। माते अमाजुरो यथा मूरास इन्द्रसख्ये त्वावतः। निषदामस चासुते। माते गोदत्र निररामराधस इन्द्रमाते गृहामहि। बृहादीधर्यः प्रवेशाभ्याभरणते दामान आदभे। इन्द्रो भागेदियं मघं सरस्वती वा सुभगा ददिर्वसु। त्वं वा चित्रदासुषे। चित्रयिद्राजा राजकायिदन्यके जके सरस्वती मनो। पर्जन्य इव ततमद्धिवृष्ट्या सहस्रमयुता ददत्। ओत्यमः आरथमद्यादं शिष्टमूतये। यमस्विना भगवो रुद्रवर्तनी आसूर्यायै तस्ततुः। पूर्वापुषं सुभगं पुरस्पृहं भुज्यं वाजेषु पूर्व्यम्। सचनावन्तं सुमतिभिः सोभरे विद्वेषसमनेहसम्। इहत्या पुरुभूतमा देवा नमोभिरश्विना अर्वाचीना स्ववसे करामहे गन्ताराधासुरो गृहम्। युवो रथस्य परिचक्रमीयत ईर्मान्यद्वामिषण्यति अस्माँ अच्छा सुमतिर्वाजुमस्पति आधेनुरेव धावतु। रथो यो वां त्रिबन्धुरो हिरण्याभीसुमस्विना अविद्या वा पृथिवी भूषति श्रुतस्तेन न सत्यागतम्। रसस्यन्तामनवे पूर्व्यं दिवि यवं मृगेण कर्षतः। आवामद्यसु मतिभिः सुभस्पती अश्विना प्रस्तुवीमहि। उपानो वाजिनीवसु जातमृतस्य पथिभिः देभिस्त्रिक्षिं मृगणात्रासदश्रवं महे क्षत्राय जिन्वसः। अयं वामद्रिभिः सुतः सोमो नरावृषण्वसु। आयातं सोमपीतये पिबातं दासुषो गृहे। आहिरुगतमस्विदादथे कोशे हिरण्यये वृषण्वसु। युञ्जाथां पीवरीरिषाः याभिः पक्षमवथो याभिरद्रिगुं याभिर्बभ्रुं विजोषसम्। ताभिर्नो भक्षूतूयमस्विनागतं विभज्यतं यदा दूरम्। यदध्रीगावो अध्रीगो इदाचिदन्नो अश्विनाहवामहे। वयं गीर्भिर्विपञ्जवाः ताभिराजातं वृषणोपमेहवं विश्वप्सुं विश्ववार्यम्। इरामं ह्यष्ठापुरभूतमानरायाधिक्रिविं वा बृहस्ताभिरागतम्। ताभिराचितः नां तावस्विना वन्दमानमुपब्रुवे। तावू नमोभिरीमहे। ताविद्रोषादाभुषसि सुभस्पतीतायामन् रुद्रवर्तनी। मानो वर्ताय रिपवे वाजिनीवसु परो रुद्रापदिख्यतम्। आसुज्ञाय सुज्ञं प्रातारथेनाश्विना वा सक्षणी। भुवे पितेव सोभरी। मनोजवसावृषणामच्युतामक्षं गमाभिरूतिभिः। आरात्ताच्चिद्भूतमस्ते अवसे पूर्वेभिः पुरुभोजसा। आनो अश्वावदश्विना वर्तिर्यादिष्टं मधुपातमानरा। गोमद्दस्राहिरण्यवत् सुप्रावर्गं सुवीर्यं सुष्टुवार्यमनाधृष्टं रक्षस्विना। अस्मिन्नावायाने वाजिनीवसु विश्वा वामानि धीमहि। ईलिष्वाहि प्रदीव्या अञ्जस्व जातवेदसम्। चरिष्णुधो मम गृभीतसोदिषम्। दामानं विश्वदर्शनेऽग्निं विश्वमनो गिरा। उदसूषे विस्पर्धसो रथानाम्। येषामाबाधऋग्मिय इह वृक्षश्च निग्रहे। उपविधावह्निर्विन्दते वसु। उदस्य सोचिरस्थाद्येदियुषोऽभ्या अजरम्। तमोज्जम्भस्य सुद्युतो गणश्रियाः। उदोनिष्ठस्वध्वरस्तवानो देव्या कृपा। अभिक्षाभासा बृहदासु शुक्वणीः। अग्ने याभिषु स्वस्तिभिर्हव्यायुक्वानानुषग्। यथा दूतो बभूथ हव्यवाहनः। अग्निं वः कूर्यं भुवे होतारं दर्शनीनाम्। समया वाचा गृहे तमो वस्तुषे। यज्ञेभिरद्भुतक्रतुं कृपा सूदयं रजत्। मित्रं न जने सुधीतमृतावनि। ऋतावानमृताय वो यज्ञस्य साधनं गिरा। उभोजेनं जुजुषन्नमसस्पते। अच्छादो अङ्गीरस्तमं यज्ञासो यन्तु संयताः। होतायो अस्ति विक्ष्वाय सस्तमः। अग्ने तव त्ये अजरेन्धानासो बृहद्भाः। अश्वा इव वृषणस्तविषीयवाः। सत्त्वं न ऊर्जां पते रयिं रास्वसुवीर्यम्। रावणस्तोके तनये समत्स्वा। यद्वावो विश्वतिः सुतः सुप्रीतो मनुषो विशि। विश्वेदग्निः प्रतिरक्षांसि सेधति। सृष्ट्यग्ने नमस्य मे स्तोमस्य वीरविस्पते। हिमायुधस्तपूषा रक्षसोदः। न तस्य मायया च न रिपुरीशीतमर्त्याः। यो अग्नये ददास हव्यदादिभिः। यस्वस्त्वावसुविदमोक्षण्युरप्रीणादृषीः। महोराजे नमुत्वा समीधीमहि। उशनाकाव्यस्त्वादिहोतारमसादयत्। आयतिं त्वामनवे जातवेदसम्। विश्वे हित्वा सजोषसो देवासो दूतमक्रत। सृष्टिरेव प्रथमो यज्ञियो भुवः। इमं वीरो अमृतं दूतं कृण्वीतमर्त्याः। पावकं कृष्णवर्तनिर्विहायसम्। सम्भूमेम यतश्रुतः सुभासं शुक्रसोदिशम्। विशामग्निमजरं प्रत्रवीड्यम्। यो अस्मै हव्यदादिभिराहुतिं मत्तो विधत्। भूरिपोषं दधत्ते वीरवत्यसाः। प्रथमं जातवेदसमग्निं यज्ञेषु पूर्यम्। प्रतिसृगे जिगमसा हविष्मति। आभिर्विधेमाग्नये ज्येष्ठाभिर्व्यस्वपत्। मङ्गिष्ठाभिर्मतिभिः सूत्रसोजिषे। नूनमर्चविगायसे स्तोमेभिस्तूरयूपवत्। ऋषे वय्यस्वदं याजाग्नये। अतिथिं मानुषाणां सूनुं वनस्पतीनाम्। विप्रा अग्निमवसे प्रत्रमीलते। महो विश्वान् अभिगतो ओभिहव्यानि मानुषा। अर्धे निषत्सि नमसाधि बर्हिषि। अहं स्वानो वार्या पुरुवं स राजः पुरुस्पृहाः। सुवीर्यस्य प्रजापतो यशस्वतः। त्वं वरो सुषाम्नेऽग्ने जनाय चोदय। सदा वसो रातिं व्यविष्ठसस्वते। त्वं यशु प्रतूरसि त्वं नो गोमतीरिषाः। महो राजस्वादिमग्ने अपाधिः। अग्ने त्वं यशा अस्य मित्रावरुणावः। रावाना सम्राजा भूतदक्षसा। सखायासीषामहि ब्रह्मेन्द्राय वज्रिणे। स्तुषभूषु गोनृतमाय धृष्णवे। शपसाह्यसि श्रुतो वृद्धहत्येन वृद्धः। मघैर्मघो नो अतिशूरदाससि। नस्तवान आभररयं चित्रश्रावस्तमम्। एके चिद्यो हरिवो वसुर्धरिः। आनीरेकमुत प्रियमेन्द्रदर्शिजनानाम्। धृषदाधृष्णोस्तवमान आभर। न ते सव्यं न दक्षिणं हस्तं वरन्त आमुराः। न परिबाधो हरिवो गविष्टिषु। आत्मा गोभिरिव व्रजं गेर्भिर्वेणान्यद्रिवः। आस्माकामं जरितुरामनः प्रणः। विश्वानि विश्वमनसो धिया नो वृत्रहन्तम। उग्रप्रणेतरधिषूवसो गहि। वयं ते अस्य वृत्रहन्विद्याम शूर नव्यसः। वसो स्पार्हस्य पुरुहूत राधसः। इन्द्र यथा ह्यस्ति ते परीतं नृतोऽसवः। अमृक्ता रातिः पुरुहूत दाशुषे। आ वृषस्व महामह महे नृतम राधसे। दृढश्चिद्दृह्य मघवन्मघत्तये। नो अन्यत्रा चिदद्रिवस्त्वं नो जग्मुराससः। मघवञ्छग्धि तव तन्न ऊतिभिः। नह्याङ्गकृतो त्वदन्यं विन्दामि राधसे। राजे द्युम्नाय शवसे च गिर्वणः। येन्दुमिन्द्राय सिञ्चत पिबाति सोम्यं मधु। राधसा चोदयाते महित्वना। उपो हरीणां पतिं दक्षं पृञ्चन्तमब्रवम्। नूनं श्रुधिस्तुपतो अश्वस्य। नह्या अङ्गपुरा च न जज्ञे वीरतरस्वत्। न कीरायाणैव थानबन्धना। येदुमध्वो मनिन्दरं सिञ्चमाध्वर्यो अन्धसः। एवा हि वीरस्तव ते सदा वृधः। इन्द्रस्तादर्हरीणां निकृष्टे पूर्यस्तुतिम्। उदानं ससवसा न बन्धना। तं वो वाजानां पतिमहूमहिस्रवस्यवाः। अप्रायुभिर्यज्ञे भर्वावृधेन्यम्। एतोन्विन्द्रं स्तवावसखायस्तोम्यं नरम्। कृष्टीर्यो विश्वा अभ्यस्ते कलित्। अगोरुधाय गविषे दुक्षाय दस्म्यं वदाः। धृतास्वादीयो मधुरश्च वोचत। यस्यामीतानि वीर्या आनराधः पर्येतवे। यो जन्म विश्वमभ्यस्ति दक्षिणा। सुहीन्द्रं यस्वदनोर्मिं वाजिनं जयम्। अर्योगयं मङ्गमानं विदासुषे। एवानोनवस्तिवैयस्वदसमन्नवम्। सुविद्वांसं चकृत्यं चरणीनाम्। पेत्थाहिर्वीनां वज्रहस्तपरिवृतम्। अगारहस्वञ्जुःपरिपदामिव। यदिन्द्राभाभरजेनादं तिष्ठकृत्वने। विद्रागुत्सायसि स्मथो निरोदय। समुत्वा नूनमीमहे नव्यं तं दृष्टसन्न्यासे। सत्त्वं नो विश्वा अभिमाजी सक्षणीः। यरक्षादं ह्रासो मुचद्यो वार्या सप्तसिन्धुषु। अधरदासस्य तुविनृम्णनी नमः। यथा वरो सुषाम्ने सनेभ्यावहोरयम्। यस्वेभ्यः सुभगे वाजिनीवति। आर्यस्य दक्षिणाभ्यस्वां सोमिनाः। स्थूलं चराधः सतवः सहस्रवत्। यत्त्वा पृच्छादीजानः कुहया कुहया कृते। एषो अपश्रितो बलोगो मतीमवतिष्ठति। ओ।